श्रीश्यामला कवचं श्रीदेव्यं वाचा साधु साधु महादेवा कथयस्व महेश्वरा येन सम्पद्विधानिना साधकानां जयप्रदम् विना जपं विना होमं विना मन्त्रं विनानुतिं यस्य स्मरणमात्रेणा साधकोदरणीपतिः श्रीभैरवं वाचा शृणु देवि प्रवक्ष्यामि मातङ्गीकवचं परं गोपनीयं प्रयत्नेन मौनेन जपमाचरेत् मातङ्गी कवचं दिव्यं सर्वरक्षाकरं नृणां कवित्वं च महत्त्वं च गजावाजिसुतादयः सुबधं सुखधं नित्यमणिमादिप्रदायकम् ब्रह्मविष्णुमहेशानां तेषामाध्या महेश्वरी श्लोकार्धं श्लोकमेकं वा यस्तु सम्यक् पटेन्नरः तस्य हस्ते सदैवास्ते राज्यलक्ष्मीर्नसंशयः साधकश्यामलां ध्यायन् कमलासनसंस्थितः योनिमुद्रां करे बद्ध्वासक्तिध्यानपरायणः कवचं तु पठेत्यस्तु तस्य स्युः सर्वसम्पदः पुत्रपौत्रादिसम्पत्तिरं ते मुक्तिश्च शाश्वती ब्रह्मरन्ध्रं सदा पायात् मन्त्रनायिका ललाटं रक्षतां नित्यं कदम्भेसी सदा ममा भ्रुवौपायच्च सुमुखी अव्यान्नेत्रे च वैणिकी वीणावती नासिकां च मुखं रक्षतु मन्त्रिणी सङ्गीतयोगिनी दं तानव्यादोष्टौ सुखप्रिया चुबुकं पातु मे श्यामाजिह्वां पायान्महेश्वरी कर्णौ देवी स्तनौ काली पातु मुखं नीपप्रिया सदा रक्षेदुदरं मम सर्वदा प्रियं करी प्रियव्यापीनाभिं रक्षतु मुद्रिणी स्कन्दौ रक्षतु सर्वाणि भुजौ मे पातु मोहिनी कटिं पातु प्रधाने सी पातु पादौ च पुष्पिणी आपादमस्तकं श्यामा पूर्वे रक्षतु पुष्टिदा उत्तरे त्रिपुरा रक्षे रक्षतु पश्चिमे द्विजया दक्षिणी पातु मेधा रक्षतु चानले प्राज्ञा रक्षतु नैरृत्यां वायव्यां सुबलक्षणा। ईशान्यां रक्षताद्धेवी मातङ्गी सुभकारिणी ऊर्ध्वं पातु सदा देवी देवानां हितकारिणी पातले पातु मां नित्या वासुकी विश्वरूपिणी अकारा दीक्षकारान्तमातृकारूपधारिणी आपादमस्तकम् पायादष्टमातृस्वरूपिणी अवर्गसम्भवा मुखं रक्षतु सर्वदा कवर्गस्थातु माहेसी पातु दक्ष भुसन्तता च वर्गस्थातु कौमारी पायान्मे वामकम्भुजम् दक्षपादं समाश्रित्य पातु वैष्णवी तवर्गजन्मावाराही पायान्मे वामपादकम् तथापवर्गजेन्द्राणी पार्श्वादीन् पातु सर्वगा यवर्गस्थातु चामुण्डा हृतोर्मूले च मे तथा हृदादिपाणिपादान्तजठराननसञ्ज्ञिकम् चण्डिका च सवर्गस्था रक्षतां मम सर्वदा विशुद्धं कण्ठमूलं तु रक्षताोडसस्वराः हृदं हृदम्बुजं मणिपूरं डादिफान्ता दशवर्णस्वरूपिणी स्वादिष्टानां तु षट्पत्रं द्वादिलान्तस्वरूपिणी दिशान्तस्वरूपाभ्यान्मूलाधारं चतुर्दलं हंसार्णमाज्ञाद्विदळं भ्रुवोर्मध्यं सदावतु हकारादिक्षकारान्तमातृकापी सरूपिणी मातङ्गीमां सधारक्षेदापादतलमस्तकम् इमं मन्त्रं समुद्धार्य धारयेद्वामके भुसे कण्ठे वा धारयेत्यस्तु स वै देवो महीश्वरः तं दृष्ट्वा देवतः सर्वा प्रणमन्ति सुदूरतः तस्य तेजः प्रभावेन सम्यग्घुन्तुं न शक्यते इन्द्रादीनां लभेत् सत्यं भूपतिर्वसगो भवेत् वाक्सिद्धिर्जायते तस्य अणिमात्यष्टसिद्धयः अज्ञात्वा कवचं देव्या श्यामलं योजपेन्नरः तस्यावस्यं तु सा देवी योगिनी भक्षयेत्तनु इह लोके सदा दुःखम् अतो दुःखी भविष्यति जन्मकोटिसदा मूको मन्त्रसिद्धिर्न विद्यते गुरुपादो नमस्कृत्य यथा मन्त्रं भवेत् धातु कवचं देव्या सफलं गुरुसेवया इह लोके नृपो भूत्वा पटेन्मुक्तो भविष्यति बोधयेत्परशिष्याय दुर्जनाय सुरेश्वरी निन्दकाय कुशीलाय शक्तिहिंसापराय च यो ददाति न सिद्ध्येतमातङ्गीकवचं शुभं न देयं सत्वदा भद्रे प्राणे कण्ठगतैरपि गोप्याद्गोप्यतरं गोप्यं गुह्यादुह्यतमं महत् दद्याद्गुरुसुशिष्याय गुरुभक्तिपराय गुरु च शिवे नष्टे गुरुस्त्राता गुरौ नष्टेन कश्चन इति श्रीशक्तितन्त्रमहार्णवे श्रीश्यामलाकवचं सम्पूर्णम्